श्रीवरदराजस्तवः श्रीवत्सचिन्नमिश्रेभ्यो नम उक्तिमदीमहे यदुक्तयस्त्रयी कण्ठे यान्ति मङ्गलसूत्रताम्। स्वस्ति हस्तिगिरिमस्तशेखरः सन्तनोतु मयि सन्ततं हरिः निस्समाभ्यधिकम् अभ्यधत्ययं देवमुपनिषदि सरस्वती। स्वस्ति हस्तिगिरिमस्तशेखरः सन्तनोतु मयि सन्ततं हरिः निस्समाभ्यधिकम् अभ्यधत्ययं देवमुपनिषदि सरस्वती। श्रीनिधिं निधिमपारमर्तिनम् अर्तितार्थपरिधानदीक्षितं सर्वभूतसुहृदं दयानिधिं देवराजमधिराजमाश्रये। नित्यमिन्द्रियपतातिगं महो योगिनामपि सुदूरगं धियः अप्यनुश्रवशिरस्सु दुर्ग्रहं प्रादुरस्ति करिशैलमस्तके। वल्लिकाश्रुतिमतल्लिकामयी येन पल्लवितविश्वशाखया स्वश्रिया करिगिरेरनुक्रियां वष्टिमृष्टिवरदं तमाश्रये। यं परोक्षमुपदेशतस्त्रयी नेति नेति पर्युदासतः वक्ति यस्तमपरोक्षमीक्षयत् एष तं करिगिरिं समाश्रये। एष ईश इति निर्णयं त्रयी भागधेयरहितेषु नोद्दिशेत् हस्तिदामनि न निर्णयेत को देवराजमयमीश्वरस्त्विति। हैकुदृष्ट्यभिनिविष्टचेतसां निर्विशेषसविशेषताश्रयं संशयं करिगिरिन्नुदत्यसौ तुङ्गमङ्गलगुणास्पदे हरौ। न्यायतर्कमुनिमुख्यभाषितैः शोधितैः सह कथञ्चन त्रयी जोषयेधरिमनं हसो जनान् हस्तिधाम सकलं जनं स्वयम् अद्भुतं महदसीमभूमकं किञ्चिदस्ति किल वस्तु निस्तुलम् इत्यघोषयदिदं तदग्रतः तथ्यमेव करिधां निदृश्यते। संवदेत किल यत्प्रमान्तरैः तत्प्रमाणमिति ये हि मे निरे तन्मतेऽपि किल मानतं गता हस्तिनाद्य परवस्तुनि त्रयी। गुणायत्तं लोके गुणिषु हिमतं मङ्गलपदं विपर्यस्तं हस्तिक्षितिधरपते तत्त्वयि पुनः गुणासत्यज्ञानप्रभृतयौ तत्त्वद्गततया शुभीभूयं याता इति निरनैष्मश्रुतिवशात् निराबाधं नित्यं निरवधि निरंहो निरुपमं सदा शान्तं शुद्धं प्रतिभटमवध्यस्य शततं परं ब्रह्माम्नातं श्रुतिशिरसि यत्तद्वरदते परं रूपं साक्षात् तदिदमपदं वाङ्मनसयोः प्रशान्तानन्तात्मानुभवज महानन्दमहिमा प्रशक्तस्तैमित्यानुकृतवितरङ्गार्णवदशं परं यत्ते रूपं स्वसदृशं दरिद्रं वरद तत् त्रयीपि स्पृक्षन्ति परनिरशने श्रम्यति परम् न वक्तुं न श्रोतुं न मणितुमतोपासि शिशुतं न च द्रष्टुं स्प्रष्टुं तदनु न च भोक्तुं हि सुशकं परं यद्वस्तुक्तं ननु वरद साक्षात् तदसि भोः कथं विश्वस्मै त्वं करिगिरिपुरस्तिष्ठस ह्यः प्रकृष्टं विज्ञानं बलमतुलमैश्वर्यमखिलं विमर्यादं वीर्यं वरद परमाशक्तिरपि च परं तेजश्चेति प्रवरगुणषट्कं प्रथमजं गुणानां निस्सीम्नां गणनविगुणानां प्रसवभूः गुणैः शब्दस्त्वेतैः प्रथमतरमूर्तिस्तव बभौ ततस्तिस्रस्तेषां त्रियुगयुगलैर्हि त्रिभिरभुः व्यवस्थाया चैषा ननु वरदसा विष्कृतिवशात् भवान् सर्वत्रैव त्वगणितमहामङ्गलगुणः वै यूहि वै स्थितिरत किलेच्छाविहृतये विभूतीनां मध्ये सुरनरतिरश्चामवतरन् सजातीयस्तेषामिति तु विभवाक्यामपि भजन् करीषा त्वं पूर्णो वरगुणगणैस्तान् स्थगयसि
परो वा व्यूहो वा विबभूतवार्चावतरणः भवन्वान्तर्यामी वरवरदयो यो भवसि वै ससत्वं सन्नैषान् वरगुणगणान् बिभ्रदखिलान् भजद्भ्यो भास्येवं सततमितरेभ्यस्त्वितरता दयाक्षान्त औदार्यं मृदिमसमता सौहृदधृती प्रसादप्रेमाग्नश्रुतिसुलभताद्यावरगुणाः तथा सौन्दर्याद्यास्तव वरदराजोत्तमगुणाः विशीमानो सङ्ख्या प्रणतजनभोगं प्रसुवते अनन्याधीनत्वं तव किल जगुर्वैदिकगिरः पराधीनं त्वां तु प्रणतपरतन्त्रं मनुमहे उपालम्भोऽभ्याम्भोः श्रयति बत सार्वज्ञमपि ते यतो दोषां भक्तेष्विह वरद नैव कलयसि पाणिपादवदने क्षणशब्दैः अम्बुजान्यपदि संवरदत्वं बाहुभिस्त्वति विशालतमालान् अञ्जनं करिगिरेरसि शृङ्गं त्वामुदारभुजमुन्नसमायत् कर्णपाशपरिकर्मसदंशम् आयताक्षमभिजातकपोलं पारणीयति वरप्रददृन्मे नीलमेघनिभमञ्जनपुञ्ज श्यामकुन्तलमनन्तशयं त्वाम् अब्जपाणिपदमम्बुजनेत्रं नेत्रसात्कुरु करीश सदा मे त्वक्च दृक्च निपिपाशति जिह्वा विह्वला श्रवणवत्परवृत्तौ नासिका त्वयि करीश तत्तेति प्राप्नुयां कथमिमां स्विदस्वस्ताम् आधिराज्यमधिकं भुवनानाम् ईशतेऽपिषु नयन किल मौलिः चूलिकामणिसहस्रमरीचेः हस्तिभूषण भवत्युदयाद्रिः धरत्युपरि भक्तजनानिति ऊर्ध्वताश्रयण सूचितशक्तिम् ऊर्ध्वपुण्ड्रतिलकं बहुमानात् किं बिभर्षि वरदस्वललाटे कर्णिका तव करीश किमेषा कर्णभूषणमुतं स विभूषा अंसलम्बि अलकभूषणमाहो मानसस्य मम वा परिक्रमा पारिजातविटपानभितोया पुष्पसम्पदुदीयात्करिनाथ तां विडम्बयति तावकबाहुषु आततातु कटकाङ्गदलक्ष्मीः मत्यमानचलपेनिलसिन्धु रोदितक्षणदशां गमितौ ते वक्षसि स्फुरितमौक्तिकहारे कौस्तुभश्च कमला च करीषा अञ्जनक्षितिभृतो यदि नामो पत्यकावरदहेममयी स्यात् तादृशी तव विभाति तु लक्ष्मीः आम्बरीबत विडम्बित विद्युत् परभागमियाद्रवेष्टमिश्रा वरदाद्यत्ववितनि निशामयामः गमिता तव वक्त्रचित्रभानोः परभागं ननु कौन्तलीतमिश्रा उभयोरपि पक्षयोस्तितीर्या विषमीभावनिराशदाष्टमीति उपमानजसम्पदेहि सेन्दोः वरदाभूद्भवतो ललाटलक्ष्म्या अलकालिचिकीर्षया किलाता सुपरीचिक्षिषया ललाटपत्ते उमशीनिकशीकृतभ्रुवौ ते वरदस्यादकृतत्वत्तस्तु नैवं श्रवशश्च द्रशश्च शब्दरूप गहनेति न हि जीववद्व्यवस्था उभयोरखिलेक्षणक्षमत्वाद् वरदातश्रवणाश्रये दृशौ ते करुणारसवाहि वीक्षणोर्मेः वरद प्रेममयी प्रवाह बाजः तततीरवनावली भ्रुवौ दृक् चलसिन्धोस्तव नासिकेव सेतुः विभवं विवृणोति विस्तृणीते रुचमाविष्कुरुते कृपामपाराम् अभिवर्षति हर्षमार्दभावं तनुते ते वरदैष दृष्टिपातः अरुणाधर पल्लवेलसन्ति वरदासौ द्विजचन्द्रचन्द्रिका ते अतिविद्रुममस्तनिस्तुलाली रुचमाविष्कुरुते हि पुष्कराक्ष स्मितनिर्झरिका विनिष्पतन्ति तव वक्षस्थलभूतले विशीर्णा व्रतप्रबिभरति हारलक्ष्मीम् अपि मुक्तावलिका नदीव तज्जा।
परिमण्डितरासमण्डलाभिः वरदाग्रातमभीष्टगोपिकाभिः अनुवर्तितदातनप्रहर्षात् इव पुल्लं हि कपोलयोर्युगं ते कमुन्नसमायताक्षमुद्या स्मितदन्तं रुचिराधरं नतभ्रू लसदंशविलम्बिकर्णपाशं मयि ते निश्चलमस्तु हस्तिनाथ पद्मायाः प्रणयरसात् समासजन्त्याः बाहुं सुबहुमतो भुजेन तेन काम्नामान्वभवदहो दशां तदा त्वे कण्ठस्थे करिगिरिनाथ कम्बुकान्तः आयामादृतपरिणद्धयोऽब्धयो वा तादृशयस्फुटमतावदिशश्चतस्रः चत्वारो वरदवरप्रदास्त्वदीयाः भासन्ते भुजपरिघासतमालनीलाः आश्लेषे वरदभुजास्तवेन्दिरायाः गोपीनाभमिमतारासबन्धने वा बन्दे वा मुदमधिकां यशोदयाहो सम्प्राप्तास्तव नवनीतमोषदोषात् सालीया इव विटपाः सपल्लवाग्राः कल्लोला इव जलदेशविद्रुमाग्राः भोगीन्द्रा इव च पाणमनिद्धवक्त्राः भासन्ते वरदभुजास्तवारुणाग्राः अम्बोदेः स्वयमभिमन्थनं च कर्ता क्षोनिद्रं पुनरबिभश्च सप्तरात्रं सप्तानां विलयति स्म कण्ठमुक्ष्णाम् अम्लाना वरद तथापि पाणयस्ते रिङ्खातो व्रजसदनाङ्गनेषु किं ते को यष्टिग्रहणवसान्नुगोपगोष्ठ्याम् आलम्बाधयनयसूत्रतोत्रयोर्वा पाणिनां वरद तवारुणत्वमासीत् सर्वाज्ञा समुचितशक्तयः सदैव त्वत्सेवानियमजुषस्त्वदेकभोगाः हेतीनामधिपतयः सदा किमेतान् शोभार्थं वरद बिभर्सि हर्षतो वा किं धातुर्गगनविधानमातृकाद्भूत् वक्षस्ते वरदवरेण्य यत्र नाम पद्माय मुखमतः कौस्तुभश्च जातौ चन्द्राका उडुनिकराय ते तु हारः अण्डानां त्वदुदरमामनन्ति सन्तः आनं तद्वरद कथं नु कार्श्यमस्य माहात्म्यं स्वत इह येषु नूनमेषां हृद्दिश्यान् महिमकरी न हीतरेषाम् सौन्दर्यामृतरसवाह वेगजः स्यात् आवर्तस्तव किल पद्मनाभनाभिः तत्पद्मं वरद विभाति कान्तिमय्याः लक्ष्म्यास्ते सकलवपुर्जिशोऽनु सद्मा या दामोदर इति नाम दातवासीत् सा दामा किल किणकारणी बभूव तन्नूनां वरदवलित्रयच्छलेन त्वन्मध्यप्रथमविभूषणी बभूव यादृग्बीजदूषितभुवि यद्वस्तु हस्तीशजातं तत्तादृक्षं फलति फलं त्वय्यपीक्षामहे तत् यस्मादण्डादूषित उदरे तावके जायमानं पद्मं पद्मानन किल फलति अण्डषण्डान् खण्डान् अग्ने यज्ञेश्वर किल जने क्वाप्यदर्शं विमर्शं विश्वाधीशा कथमिति तन्निर्णयं वर्णयामः व्यावक्रोशी नृषिसमुदिता यानुपाश्रित्य तेऽपि ब्रह्माद्यस्ते वरदजनितास्तुन्दकन्दारविन्दे मुष्णन् कृष्णप्रियनिजजनै जय्यहय्यङ्गवीनं धाम्ना भूम्ना वरदहीयया त्वं यशोदाकराभ्यां बद्धो बन्धक्षपणकरणीं तां किलाद्यापि मातुः प्रेम्णा गात्राभरणमुदरा बन्धनाख्यं बिभर्सि सौन्दर्याख्या सरिदुरसी विस्तीर्य मध्यावरुद्धा स्थानाल्पत्वाद्विषमगतिजा वर्तगर्थाभनाभिः प्राप्य प्राप्ता प्रतिमजगणं विस्तृता हस्तिनाथा श्रोतो भेदं भजति भवतः पाददेशापदेशात् रम्भास्तम्भा करिवरकराकारभासारभाजाः वेषाश्लेषा अपि मरकथा स्तम्भमुख्यास्तुलाख्याः
सर्वाः साम्यं सम्यग् वरद न ददु सर्वमूर्वोस्त्वदूर्वोः न ह्यैश्वर्यं ददति न तथा यौवनारम्भजृम्भात् या ते गात्रे वरदजनिता कान्तिमय्यापगाभूत् तस्या श्रोतो युगळमिह यद्याति पादाप्रवादम् तज्जातोर्ध्वा भ्रमियुगमिवोद्भानुनीझानुनीते स्याद्युक्ष्णोर्वा ककुदयुगलं यौवनैश्वर्यनाम्नोः प्रेम्णा ग्रातुं करिगिरिशिरोद्धोमुखी भावबाजोः अङ्घ्रिद्वन्द्वा ह्वयकमलयो दण्डखाण्डायमाने अद्रिस्पर्शोद्भवशुकत उत्कण्टके रोमहर्षात् द्रष्टुर्दृष्टिर्वरद किमलं लङ्घितं जङ्गिके ते भक्तानां यद्वपुषि दहरं पण्डितं पुण्डरीकं यच्चाम्लानां वरद सतताध्यासनादासनाब्जम् आम्नायानां यदपि च शिरो याश्च मूर्धा शटारेः स्त्याद्रेर्वा किमति सुखदं तेषु पादाब्जयोस्ते पद्या स्वद्याङ्गुलिषु वरदा प्रान्ततः कान्तिसिन्धोः वीची वीति विभवमुभयिष्वम्बसो लम्बितासु विन्दन्निन्दु प्रतिफलनजां सम्पदं किं पदं ते छाया चद्मा न कवितदितां लम्बितः सुम्बितः सन् शम्भोरम्भोरुहमुखसखा सांसहाङ्कः सशाङ्कः कुर्वं सेवां वरदविकलो वृत्तहीनः सुवक्रः त्वत्पादाब्जे प्रियमुखनखच्छद्मनाश्रित्य नित्यं सद्वृत्तो भूत् स तु दशगुणः पुष्कलो निष्कळङ्कः त्वत्पादाब्जे प्रजाता सुरसरिदभवत् प्राक्चतुर्धा तथास्तासु एकां दत्ते ध्रुवसत्रिभुवनं मा पुनः त्रीन्पतो भावयन्ति तत्रैकाकं व्रजन्ति शिवयति तु शिवं सा पुनः सत्पदाभूत् तास्वेकाघां पुननवरदा सगरजस्वर्गसर्गं चकार परिजनपरिबर्हा भूषणान्या उदानी प्रवरगुणगणाश्च ज्ञानशक्त्यादयस्ते परमपदमताण्डानि आत्मदेहस्ततात्मा वरद सकलमेतत् संश्रितार्थं च कर्ता अनाप्तं ह्यप्तव्यं न तव किल किञ्चिद्वरदते जगज्जन्मस्तेम प्रलयविदयो धीविलसितं तथापि क्षोदीयः सुरनरकुलेष्वाश्रितजनान् समाश्लेष्टुं पेष्टुं तदसुखकृतां चावतरसि विवेकदीयम् एकतो ह्यभिनिवेशलेशो हरेत् महत्त्वभिनिवेशनं किमुत तन्महिम्नस्तव अहो विषदृशे जगत्तव ततर्थपार्थादिकं निजं जनमुदञ्चयन् वरदतां समाश्लेषकः संश्लेषे भजतां त्वरा परवशकालेन संशोध्यतान् आनीय स्वपदे स्वसङ्गमकृतं शोधुं विलम्बं बत अक्षाम्यं क्षमिनां वरो वरद सन् अत्रावतीर्णो भवेः किं नाम त्वमसंश्रितेषु वितरन् वेषं वृणीषेतु तान् वरद यदि न भुव्यवातरिष्यः श्रुतिविहितः त्वदुपासनार्चनाद्याः कर्णपतविदूरगे सति त्वयि अविषयता निकृताः किला भविष्यन् यदपराधसहस्रम् अजस्रजं त्वयि शरण्य हिरण्य उपावहत् वरद तेन चिरं त्वमविक्रियः विकृतम् अर्भक निर्भजनादगाः त्वामामनन्ति कवयः करुणामृताब्धे ज्ञानक्रिया भजन लभ्यमलभ्यमन्यैः एतेषु केन वरदोत्तरकोशलस्ताः पूर्वं सदूर्वम् अभजन्त हि जन्तवस्त्वाम् भवत्सु वात्सल्यवशात् समुत्सुकः कामम् अत्रावत्रेर्वरप्रदा भावेश्च तेषां सुलभोत किं विधं यदङ्गधाम्ना नियतः पुरारुदः नरसिंहतनुरगौणी समसमय समुद्भवश्च भक्तगिरः स्तम्भे च सम्भवस्ते पिशुनयति परेशतां वरद आपत्रयीमयदवानलदह्यमानं मुह्यन्तमन्तमवयन्तमनन्तनैव स्थातुं प्रयातुमुपयातुमनीशमीश हस्तीश दृष्टि अमृतवृष्टिभिराभजेताः अनाविरुद्धविदिशासु दशासु चाहो वन्देर्मनोरथशतैर्युगपद्विकृष्टः त्वत्पादयोरनुदितस्पृह एष सोऽहम्
न स्वस्ति हस्ति गिरिनाथ निशामयामि हैर्निर्भयोऽस्मि अविनयोऽस्मि यतस्त्वदङ्घ्रौ लिप्सामलब्धवति चेतसि दुर्विनीते दुष्कर्म वर्म परिकर्मित एष सोऽहम् अग्रे वरप्रद तव प्रलपामि किञ्चित् सव्याधिराधिरवितुष्टिरनिष्टयोगः स्वाभिष्टभञ्जनममर्षकरो निकर्षः कृन्तन्ति सन्ततमिमानि मनोमदीयम् हस्तीश न त्वदभिलाषनिधिप्रहाणिः विद्वेषमानमदरागविलोभमोहादि आजानभूमिरहमत्र भवे निमज्जन् निर्द्वन्द्वनित्यनिरवद्यमहागुणं त्वां हस्तीशकश्रयितुमीक्षितुमीप्सितुं वा पुत्रादयः कथममी मयि संस्थिते स्युः इत्यप्रतिक्रिय निरर्थकचिन्तनेन दूयेन तु स्वयमहं भवितास्मि कीदृग् इत्यस्ति हस्तिगिरिनाथ विमर्शलेशः कम्पाचलं बहुलदुःखमनर्थहेतुः अल्पीय इत्यपि विभृष्टिषु दृष्टदोषं दुर्वासना दृढिमतः सुखमिन्द्रयोत्थं हातुं न मे मतिरलं वरदादिराज बुद्ध्वा च नो च विहिता करणैर्निषिद्धा संसेवनैस्त्वदपचारशतैरसह्यै भक्तागसामपि शतैर्भवताप्यगण्यैः हस्तीशवाक्तनुमनोजनितैर्हतोऽस्मि त्वद्दास्यमस्य हि मम स्वरसप्रसक्तं तच्चोरयन्नयमहं किल च स्खलप्राक् त्वं मामकीन इति मामभिमन्यसे स्म हस्तीश संशयतनस्तमिमं विवादं भोगायि मे विदिशिवादिपदं च किञ्च स्वात्मानुभूतिरिति या किल मुक्तिर्युक्ता सर्वं तदूषजलजोषमहं जुषेय हस्त्याद्रिनाथ तव दास्य महारसग्नः विषय विषधरव्रजव्याकुले जननमरणनक्रचक्रास्पदे अगतिरशरणो भवाब्धौ लुटन् वरद शरणमित्यहं त्वां वृणे अकृतसुकृतकः सुदुष्कृततरः शुभगुणलवलेश देशातिगः अशुभगुणपरः सहस्रावृतः वरदमुरुदयं गतिं त्वां वृणे शरणवर्णवागीयं योदिता न भवति बत सापि धीपूर्विका इति यदि दयनीयता मय्यहो वरद तव भवेत् ततः प्राणिमि निरवधिषु कृतेषु चागस्वहो मतिरनुशयिनी यदि स्यात् ततः वरद हि दयसे न संशेमहे निरनुषधियो हता हैवयम् शरणवर्णवागीयं याद्य मे वरद तदधिकं न किञ्चिन्मम सुलभमभिमतार्थदं साधनं तदयमवसरो दयायास्तव विषयविषयिनी स्पृहा भूयसी तव तु चरणयोर्न साल्पापि मे वरदननुभरस्तवैव त्वयं यदुत तव पदस्पृहा जन्म मे यमिह मतिरस्मदुज्जीवनी वरद तव खलु प्रसादादृते शरणमिति वचोऽपि मे नोदीयात् त्वमसि मयि ततः प्रसादोन्मुखः वरदय विह वस्तु वाञ्छाम्यहं तव चरणलभाविरोधस्ततः यदि न भवति तत्प्रदेहि प्रभो झटिति वितरपादामेवान्यथा तदपि किमपि हन्त दुर्वासना शतविवशतया यदभ्यर्थये तदु तुलदया सार्वसर्वप्रदा पवितरवरद क्षमां भोनिदे यमितरदतापि वा यद्यथा वितरसि वरद प्रभो त्वं हि मे तदनुभवनमेव युक्तं तु मे त्वयि निहितभरोऽस्मि सोऽहं यतः यतासि यावानसि योऽसि यद्गुणः करीशयादृग्विभवो यदिङ्गितः तथाविधं त्वाहमभक्तिदुर्ग्रहं प्रपत्तिवाचैव निरीक्षितुं वृणे ये दयाळो वरदक्षमानिदे विशेषतो विश्वजनीन विश्वद हितज्ञ सर्वज्ञ समग्रशक्तिक प्रसह्य मां प्रापय दास्यमेव ते स्वकैर्गुणैः स्वैश्चरितैः स्ववेद
वदनात् भजन्ति ये त्वां त्वयि भक्तितोत्तव करीश तेषामपि तावकी दया तथावकृत्सैव तु मे बलं मथम् यदि त्वभक्तोऽप्यगुणोऽपि निष्क्रियः निरुद्यमो निष्कृतदुष्कृतो न च लभेयपादौ वरदस्फुटास्ततः क्षमादयाद्यास्तव मङ्गला गुणः विलोकनैर्विभ्रमणैरपि भ्रुवोः स्मितामृतैरिङ्गितमङ्गलैरपि प्रचोदितस्ते वरदप्रहृष्टधीः कदा विधास्ये वरिवश्यनं तव विविश्य विश्वेन्द्रियतर्षकर्षणीः मनस्तले नित्यनिखातनिश्चलाः सुधासखीर्हस्तिपते सुशीतलाः गिरश्रवस्या शृणुयाम तावकीः अशेषदेश किल कालयोगिनीषु अहं तवस्ता स्वकिलास्वनन्यधीः अशेषदास्यैकरतिस्तदाचरन् करीशवर्तेय सदा त्वदन्तिके इमं जनं हन्त कदाभिषेक्ष्यति त्वदक्षिणद्योर्वरदश्रमापः अकृत्रिमप्रेम रसप्रवाहजा वृषत्वरी वीक्षणवीचि सन्ततिः सदात्मत्वेऽपि तदातनत्ववत् नवीभवत् प्रेम रसप्रवाहया निषेवितं त्वां शततोत्कयाश्रिया करीश पश्येम परशतं समाः समाहितैः साधु सनन्दनादिभिः सुदुर्लभं भक्तजनैरदुर्लभम् अचिन्त्यमत्यद्भुतमप्रतर्कणं वरप्रदत्वत्पदमाप्नुयां कथं समाहितैः साधु सनन्दनादिभिः सुदुर्लभं भक्तजनैरदुर्लभम् अचिन्त्यमत्यद्भुतमप्रतर्कणं वरप्रदत्वत्पदमाप्नुयां कथं रामानुजाङ्घ्रिशरणोऽस्मि कुलप्रदीपः त्वासीत् सायामुनमुनेः स च नाथवंश्यः वंशः पराङ्कुशमुने स च सोऽपि देव्याः दासस्तवेति वरदास्मि तवेक्षणीयः रामानुजाङ्घ्रिशरणोऽस्मि कुलप्रदीपः त्वासीत् सायामुनमुने स च नाथवंश्यः वंशः पराङ्कुशमुने स च सोऽपि देव्याः दासस्तवेति वरदास्मि तवेक्षणीयः इति वरदराजस्तवः समाप्तः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। अस्मद्गुरुभ्यो नमः।